अथ षष्ठोऽध्यायः ॐ देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आदधेनाद्य सीतमहग्ने रक्षसो ग्रीवा अपि कृन्तामि यवोऽसि यवयास्त्वद्वेषो यवयादाथीः दिवे त्वान्तरिक्षायित्वा पृथिवीत्वा शुन्धन्तां लोकापि त्रिषदनापि त्रिषद नमसि अग्रे नीरसि स्वावेशमुन्ने त्रीणामेतस्य वित्तापदित्वाश्चास्यति देवस्त्वा सवितामद्वा नक्तिषु पिप्पलाभ्यस्तौषधीभ्यः दिवमग्रेणास्पृक्ष आन्तरिक्षम् मध्येनाप्रापृथिवीमुपरेणाग्नेः या ते दामान्युश्वसिकमध्ये यत्र गावो भूरिशृङ्गा अयासाः अत्र हैतदूरुगायस्य विष्णो परमम् पदमवधारि भूरि ब्रह्मवनित्वा क्षत्रवनीरायस्पोषवनिपर्योहामि ब्रह्म दृग्ेह क्षत्रं दृग्ेहायुर्दृग्ेह प्रदान् दृग्ेह विष्णो कर्माणि पश्यतिपस्पशे इन्द्रस्य युज्यः सखा तद्विष्णो परमं पदज्ञे सदा पश्यन्ति सूरयाः दिवीव चक्षुरातथम् दिवीरसि परित्वा दैवीर्विशो वेन्ताम् परिमं यजमानग्रायो मनुष्याणां दिवसूरस्येषते पृथिव्यां लोकारण्यस्ते पशुः उपावीरस्युप देवान् देवीर्विषप्राभूरुषिजो वह्नीतमान् देवत्वष्टर्वसूरन हव्याते स्वदन्तां देवतीरमद्रम् तीरमद्धुं बृहस्पते धारया वसूनि ऋतस्य त्वा देवः विप्पाशेन प्रतिमुञ्चामि दर्शान्मानुषः देवस्य त्वा सविषु प्रसवेश्वनोर्बाहुभ्यां पूष्णोऽस्ताभ्याम् अग्निशोमाभ्याञ्जुष्टन्नियूनज्मि अभ्यस्तौषधीभ्यः प्रोक्षाम्यनुत्वा मातामन्यतामनुपितानुभ्राता सगभ्यो नु सखा सयोध्यः अग्निशोमाभ्यां त्वा युष्टं प्रोक्षामि अपां पेरुरस्यापो देवीः सदन्तु स्वात्तं चित्सद्देव हविः सन्ते प्राणो वातेन गच्छताग्निसमङ्गानि यजत्रैः संयजमान आशिषा घृतेनाक्तौ पशुन्त्रायेताग्निरेव यजमाने प्रियन्धा आदिशा पुरोरन्तरिक्षात् सजो देवेन वातेन अस्य हविषस्त्वनायजसमस्य तन्वा भव वर्षो वर्षीयसि यज्ञे यज्ञपतिन्धाः स्वाहा देवेभ्यो देवेभ्यः स्वाहा माहिर्भूर्मा प्रदाकुः नमस्तहातामानर्वाप्रेहि कृतस्य पुल्या उप कृतस्य वध्या उप देवीरापशुद्धा वोर्ध्वग्रेषु परिविष्टा देवेषु सुपरिविष्टा वयं परिवेष्टारो भूयास्मा वाचन्ते सुन्धामि प्राणन्ते सुन्धामि चक्षुस्ते सुन्धामि श्रोत्रं ते सुन्धामि नाभिन्ते सुन्धामि मेढ्यन्ते सुन्धामि पायुन्ते सुन्धामि चरित्राग्रस्ते सुन्धामि मनस्थाप्यायतां वाग्राप्यायतां प्राणस्थाप्यायतां चक्षुस्थाप्यायताग्निश्रोत्रं ताप्यायताम्
यत्ते क्रूरं यदास्ति संतत्ताप्याय सान्तत्ते निष्ट्याय सान्तत्ते शुद्ध्यचुक्षमोऽग्रः ओषधेत्राय सस्वती ते मैरग्निः रक्षसां भागोऽसि निरस्तग्ने रक्षाः इदमहग्ने रक्षोऽभिदिष्टामिदमहग्ने रक्षो वैबाधे इदमहग्ने रक्षो धमन्तमो नयामि विदेन द्या वा पृथिवी प्रोन्वातां वायो वे शोकानां जुषानो अग्निराज्यस्य वेतु स्वाहा स्वाहा कृते ऊर्ध्वनभसन्नार्तं गच्छतम् सन्ते मनो मनसा सम्प्राणप्राणेन गच्छताम् रेलस्य अग्निष्ट्वा श्रीणात्वापस्वासमरिणन् वाचस्य त्वाद्राज्यै पूष्णोरग्निह्या ऊष्मणो व्यशिषते प्रयूतं द्वेषाः घृतं घृतपावानः पिबत वसां वसा पावानः पिबत अन्तरिक्षस्य हविरसि स्वाहा दिश प्रदिश आदिशो विदिश उद्दिशो दिग्भ्रस्वाहा ऐन्द्रप्राणो अङ्गे अङ्गे निधीद ऐन्द्र उदानो अङ्गे अङ्गे निधीधे देवत्वष्टर्भूरी ते सज्ञे स मे चु सलक्ष्मायदिषु रूपं भवाति देवत्रायन्तमवशेषकायो नु त्वामाता सर्वो मदन्तु समुद्रं गच्छ स्वाहा देवज्ञे स वितारं गच्छ स्वाहा अन्तरिक्षं गच्छ स्वाहा मित्रावरुणो गच्छ स्वाहा अहोरात्रे गच्छ स्वाहा छन्दाग्नेशि गच्छ स्वाहा द्यावा पृथिवी गच्छ स्वाहा सोमं गच्छ स्वाहा अग्निं वैच्छ स्वाहा नभो दिव्यं गच्छ स्वाहा अग्निं वैश्वानरं गच्छ स्वाहा मनो मेहाद्यच्छ दिवन्ते धूमो गच्छ त्वन्तरिक्षं ज्योतिः पृथिवीं भस्मनापृण स्वाहा मापो मौषधीर्हिङ्गेधाम्नो धाम्नो राजुद्गच्छतो वरुणनो मुञ्च यदामुरज्ञा इति वरुणेति सपामहे ततो वरुणनो मुञ्च सुममित्र्या नामवोषधयः सन्तु दुर्मित्र्यास्तस्मै सन्तु योऽस्मां देष्टियं च वयं दृष्मः इदमापप्रवहत यत्किञ्च दुरितं मयि यद्वाहमभिदुद्रोह यद्वा शेप उदाशेषं हविष्मधीर्मावो हविष्माम् आविवासति हविष्मां देवो अध्वरो हविष्माम् अश्रुसूर्याः अग्नेरोपन्न गृहस्य सदसि साधयामि इन्द्राग्न्योर्धागधेयेश्च मित्रावरुणयोर्भागधेयेश्च विशेष देवानां भागधेयेश्च अमूर्या उपसूर्येयाविर्वासूर्यः सह तानो हिन्वन्त्वद्वरं हृदे त्वा मनसे त्वा दिवे त्वा सूर्याय त्वा ऊर्ध्वो अध्वरं दिवि देवेषु होत्रायच्छ सोमराजं विश्वास्त्वं प्रजा उपावरोह विश्वास्त्वां प्रजा उपावरोहन्तु शृणोत्वग्निः समिधाहं मे शृण्वन्त्वापो दिशाश्च देवीः श्रोताग्रावाणो विदुषो न यज्ञज्ञं शृणोतु देवस्य विदाहवम् मे स्वाहा देवीरापो अपान्नपाद्यो वूर्मिर्ह विश्याः इन्द्रियावान्मदिन्तमः तन्देवेभ्यो देवत्रादातशुक्रवेभ्यः येषां भागस्थ स्वाहा काशीर
से समुद्रस्य त्वाक्षित्याम् नयामि समापो अभ्युलग्नस्य समोषधिभिरोषधीः यमग्ने पुरुषमर्त्यमपावाजेषु यञ्जुनाः स यं चाशस्वतीरिष स्वाहा देवस्य त्वा सविदुप्रसवेश्वरो बाहुभ्यां पूष्णो हस्ताभ्याम् आददे रावासि गभीरमिमध्वरं कृतीन्द्राय सुषूतमम् उत्तमेन पविनोर्जस्वन्तं मधुमन्तं पयस्वन्तं निग्राभ्याश्च देवश्रुतश्च पयतमा मनो मे तर्पयत वाचं मे तर्पयत प्राणं मे तर्पयत चक्षुरं मे तर्पयत श्रोत्रं मे तर्पयत आत्मानं मे तर्पयत प्रजां मे तर्पयत पशून् मे तर्पयत गणान् मे तर्पयत गणामे मानसं इन्द्राय त्वा वसुमते रुद्रवत इन्द्राय त्वादित्यवते इन्द्राय त्वा विमातिग्नेशेनाय त्वा सोममृते विष्णवे त्वा राय स्पोषते यत्ते सोमदिविद्योतिर्यत्पृथिव्यायधुरान्तरिक्षे तेनास्मै यजमानायुराये कृध्यति रात्रे वोचः स्वात्राश्च ऋत्रतुरो रातो गोचा अमृतस्य पत्नीः ता देवीर्देवत्रेमयि यज्ञं न यथोपहूसा सोमस्य विपता मानवेर्मासं वृक्ता ऊर्जन्तस्वदिशने वीद्विषतिवीलये सामूर्जं ददाथाम् पाप्मा अतो न सोमाः प्रागपामृदगधरात् सर्वतः स्वादिशादावन्तु अम्बरिष्परसमरीर्वीदाम् त्वमङ्गप्रसज्ञे शिशो देवस्य विष्टमर्त्यम् न त्वदन्यो मघवन्नस्ति मद्विजेन्द्रब्रवीमि च वचाः ॐ इति श्रीकाण्डसंहितायां षष्ठोऽध्यायः।